ॐ शुक्लां ब्रह्मविचारसार परमां माद्यं जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिं प्रदां शारदाम्। ॐ मा स्वसते न इन्द्रो वृद्धसरावाः स्वसते नः पूषा विश्ववेदाः स्वसते न शतार्क्ष्यो अरिषटानेमिः स्वसते नो बृहस्पतिर्दधातु भद्रां कर्णेभिः श्रेणुयामदेवा भद्रां पश्येमाक्षविर्यजत्राः स्थिरैराङ्गैस्तुषुतो वा गुंससतानो विभ्यासे मायेते वायेतां जदायोः द्योः शान्तिरान्तरिकछग्गो शान्तेः परे देवे शान्तिरापः शान्तिरोखादायाः शान्तेः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधे देव सवेतद्दुरेता निपराशुभ जतभद्रान्तान्न आशुभ हरिः ॐ।